मित्राणि सुप्रभातं। भाद्रमासस्य शुक्ला पक्षे द्वादशी तिथौ भवतां सर्वेषां स्वागतम्। अद्य वयं गीतायाः प्रथमोऽध्यायस्य 38 श्लोकतः 42 श्लोकपर्यन्तं पठामः। आदौ उच्चारणं कुर्मः स्वरेण, अनन्तरं शब्दम् अपि जानीमः, अनन्तरं पुनः उच्चारणं कुर्मः, अनन्तरं तस्य अर्थं व्याख्यां च जानीमः। आगच्छन्तु। ॐ वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। ॐ श्री परमात्मने नमः। अथ श्रीमद्भगवद्गीता प्रथमोऽध्यायः अर्जुनविषादयोगः। अर्जुन उवाच यद्यपेते न पश्यन्ति लोभोपहतचेतसः कुलक्षयकृतं दोषं मित्रद्रोहे च पातकं कथं न ज्ञेयमस्माभिः पापोदस्मान्निवर्तितुं कुलक्षयकृतं दोषं प्रपश्यद्भिः जनार्दन। कुलक्षये प्रणश्यन्ति कुलोधर्मा सनातनाः धर्मे नष्टे कुलं कृष्णम् अधर्मो अविभवतुतः अधर्माविभवात् कृष्णो प्रदुष्यन्ति कुलस्त्रियः त्रिषु दुष्टासु वार्ष्णेय जायते वर्णशङ्कर शङ्करो नरकायैव कुलज्ञानं कुलस्य च पतन्ते पितरो ह्येषां लुप्तपिण्डोदको क्रियाः। इदानीम् अर्थं जानीमः। अर्थं न शब्द। यद्यपि एते न पश्यन्ति लोभोपहतचेतसः कुलक्षयकृतं दोषं मित्रद्रोहे च पातकं कथं न ज्ञेयम् अस्माभिः पापात् अस्मात् निवर्तितुं कुलक्षयकृतं दोषं प्रपश्यद्धि जनार्दन। कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनाः धर्मे नष्टे कुलं कृष्णम् अधर्मो अविभवति उतः अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेयो जायते वर्णशङ्कर। यद्यप्यते न पश्यन्ति लोभोपहतचेतसः कुलक्षयकृतं दोषं मित्रद्रोहे च पातकं कथं न ज्ञेयमस्माभिः पापदस्मान्निवर्तितुं कुलक्षयकृतं दोषं प्रपश्यद्भिः जनार्दन। एतस्य अर्थः किमस्ति? हे जनार्दन, यद्यपि एते लोभोपहतचेतसः कुलक्षयकृतं दोषं मित्रद्रोहे पातकं च न पश्यन्ति, तथापि कुलक्षयकृतं दोषं प्रपश्यद्भिः अस्मात् पापात् निवर्तितुं कथं न ज्ञेयम्। अस्मिन् श्लोके यद्यपि एते तृष्णाविष्टाचित्ताः युद्धात् जायमानं वंशनाशं मित्रद्रोहं च अनर्थं न जानन्ति, तथापि तत्सर्वं
जानन्तः वयं किमर्थमस्मात् युद्धरूपात् पापकार्यात् विमुखाः न भवेम। विमुखेः सत्येव अस्य अनर्थस्य निवारणं शक्यम् इति तदैव युक्तम् इति मे मतिः। अनन्तरं किं वदति? कुलक्षये प्रणश्यन्ति कुलधर्मः सनातनः धर्मे नष्टे कुलं कृष्णम् अधर्मो अभिभवतु उतः। कुलक्षये सनातनः कुलधर्मः प्रणश्यन्ति धर्मे नष्टे कृष्णम् उतः कुलम् अधर्मो अभिभवति इति। इत्युक्ते कुलानि यदि नश्यन्ति तर्हि सनातनाः कुलधर्माः नश्यन्ति। धर्म यदि नष्ट भवति तर्हि अधर्म कुलानि आवृत्य तिष्ठति इति। अनन्तरं वदति किम्? अधर्माविभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः त्रिषु दुष्टासु वंशनेय जायते वर्णशंकर। हे गोविंद, अधर्म यदि कुलानि आवृणोति तर्हि कुलस्त्रियः प्रदुष्यन्ति। ताः यदा प्रदुष्यन्ति तदा वर्णशंकर भवति एव। अनन्तरं किं वदति? शंकरो नरकायैव कुलज्ञानं कुलस्य च पतन्ति पीतरहि येषां लुप्तपिण्डदको क्रियाः। इत्युक्ते शंकर कुलज्ञानं कुलस्य च नकराय एव भवति येषां पितरः लघुपिण्डदको क्रिया पतन्ति। तात्पर्यमेवमेव अस्ति। वर्णशंकर नरकस्य कारणं भवति। तेन कुलघातकाः कुलानि च नरकं गच्छन्ति। तेषां पितरः पिण्डदक वञ्चिताः भवन्ति। ततश्च ते नरके पतन्ति इति। अत्रैव इदानीं बङ्गभाषया अहं वदामि। বলছেন, যদি লোভে ভষ্টচিত্ত হয়ে এরা কুলনাশ হতে উৎপন্ন দোষ এবং মৃত্যুদের সঙ্গে বিরোধের কোনো পাপ দেখছে না, কিন্তু হে জনার্দন, কুলনাশজনিত দোষ জেনেও আমরা কেন এই পাপ হতে বিরত হব না? কুলক্ষয়ে নতুন সনাতন কুলধর্ম নষ্ট হয়। ধর্ম নষ্ট হলে সমস্ত কুলেই পাপ ছড়িয়ে পড়ে। হে কৃষ্ণ, পাপ অত্যন্ত বৃদ্ধি পেলে কুলস্ত্রীগণও দুষ্ট হয়। হে বাঞ্ছেয়, কুলস্ত্রীগণ দুষ্ট হলে বর্ণসংকর উৎপন্ন হয়। বর্ণসংকর উৎপন্ন হলে তবে কুলঘাতকদের এবং কুলকে নরকগামী করে এবং শ্রদ্ধা শ্রাদ্ধ তর্পণ হতে বঞ্চিত হওয়ায় পিতৃপুরুষগণও অধোগতি প্রাপ্ত হন ইতি। এই হল অদ্যতন পাঠনस्य अर्थ श्लोकानाम् अर्थ। अत्रैव प्रश्नाः भवन्ति। प्राणश्यन्ति के प्राणश्यन्ति? न कुलधर्माः प्राणश्यन्ति। कीदृशः कुलधर्माः प्राणश्यन्ति? न सनातनाः कुलधर्माः प्राणश्यन्ति। कस्मिन् सनातनाः कुलधर्माः प्राणश्यन्ति? न कुलक्षये सति सनातनाः कुलधर्माः प्राणश्यन्ति। तेन किं? न तेन अभिभवति। कः अभिभवति? अधर्म अभिभवति इति। अभिभवति इत्युक्ते आक्राम्यति। स्पष्टम्। अनन्तरं वदति प्रदुष्यन्ति। का प्रदुष्यन्ति? न कुलस्त्रियाः प्रदुष्यन्ति। कस्मात् कुलस्त्रियाः प्रदुष्यन्ति? अधर्माभिभावात् कुलस्त्रियाः प्रदुष्यन्ति। अस्मिन् वाक्ये सम्बन्धः किम् अस्ति? न कृष्ण। हे कृष्ण, तेन किं जायते? कः जायते? वर्णशंकर जायते। कदा वर्णशंकर जायते? न दुष्टासु श्रुतिषु वर्णशंकर जायते। कासु दृष्टासु वर्णशंकर जायते? न स्त्रीषु दृष्टासु वर्णशंकर जायते। अनन्तरमस्ति भवति। कः भवति? शंकरः भवति। शंकरः कस्मै एव भवति? नरकाय एव भवति शंकरः। शंकर केषां नरकाय एव भवति? न
न शङ्कर कुलज्ञानं नरकाय एव भवति। शङ्कर कुलज्ञानं पुनश्च कस्य नरकाय एव भवति। शङ्कर कुलज्ञानं कुलस्य च नरकाय एव भवति। तेन किं न तेन पतन्ति। के पतन्ति? पितरः पतन्ति। पितरः कीदृश पतन्ति? न लुप्तपिण्डदको क्रिया पतन्ति इति। केषां पितरः लुप्तपिण्डदको क्रिया पतन्ति? न येषां पितरः लुप्तपिण्डदको क्रिया पतन्ति इति। अतः वर्णशङ्कर नरकस्य कारणं भवति। तेन कुलघातकाः कुलानि च नरकं गच्छन्ति। तेषां पितरः पिण्डदको वञ्चिताः भवन्ति, ततश्च ते नरके पतन्ति इति। धन्यवादः। अद्य एतावत् पर्यन्तं। पुनः श्वः वयम् इतः पठामः। शान्तिमन्त्रेण समर्पयामि। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांति। नमो नमः। पुनर्मिलामः।